गोविंदाय नमः। विष्णु मधुसूदनादिक्रमादामन श्रीधर हर्षुजद पद्मनाभ दामोदर संकर्षण वासुदेव प्रद्युम्नानुरुद्ध पुरुषोत्तम अधोक्षजा नारसिंह अच्युत जनार्दन उपेन्द्र हरेः श्रीकृष्णाय नमः। श्रीकृष्ण परब्रह्मणे नमो नमः। यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गलाः त्रयोः संसृणात्म सां सर्वतो जयमङ्गलं लाभस्तेषां जयस्तेषां गुरस्तेषां पराभवः येषां देवरस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरां श्रीरां भोजो भोजो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायण नमोऽस्तुते। श्रीलक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। अरुन्धतीवसिष्ठाभ्यां नमः। श्रीसीतारामाभ्यां नमः। सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः। अयं मुहूर्तः शुभमुहूर्तो अस्तु। प्राणानादन्या उत्तिष्ठन्तो भूतपिशाचाः एते भूम्भारकाः एतेषां ब्रह्मकर्मर्भे अङ्गुल्याग्रे नासिकाग्रे सम्पीड्यं पापनाशनं प्राणायामविधिं प्रोक्तं शुभः परिकल्पितम्। ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसामृतं ब्रह्म भूर्भुवस्सु पुरं मम देवदेवस्य उपात्त समस्त दुर्दक्षे द्वारा श्री परमेश्वरमुद्यस्य श्री परमेश्वर प्रीत्यभ्यं शुभाभ्यां शुभे शोभनाभ्युदय मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपदार्थे श्वेतवराह कल्पे वैशुन्द्रे कलुजे प्रथमपादे जम्बोद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य आग्नेय प्रदेशे काञ्ची कावेर्य मध्यप्रदेशे समस्त देवता ब्राह्मण हरिहर विश्वेश्वर गुरु चरणारविन्द सन्निधौ अस्मिन् वर्तमान व्यवहार गजान्द्रमाणेन श्री प्रभात संवत्सराणाब्धे स्वस्य श्री पराभरमन्त्रे दक्षिणायने ग्रीष्म ऋतौ आषाढमासे कृष्णपक्षे द्वितीयायां वासरः भृगुवासरे शुभ नक्षत्रे धनिष्ठा नक्षत्रे सौभाग्ययोगे तैतुलकर्ण एवं गणविशेषायां शुभतिथौ श्रीमान् श्रीमतः अस्य स्वामिनः अखिलाण्डकोटि ब्रह्माण्डनायकस्य आदिमध्यान्तरहितस्य सकल भुवन संरक्षण विचक्षण सृष्टि संहार तिरोधानकारकस्य श्री मंगलगौरिबाङ्गेश्वर स्वरूपस्य श्री मीनाक्षी सुंदरेश्वर स्वामिनः अखंड महिमा सत्यधं तेज संपादना सत्यधं सर्वेषां श्री नागसाई सर्वेषां यजमानानां संघे स्थितानां सह भक्तजनानां क्षेमस्थैर्धर्मजाभयायुरारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाम्यमोक्ष चतुर्विध फलपुरुषाभिवृद्ध्यर्थं श्री मंगलगौरिबाङ्गेश्वर स्वामिनः प्रीत्यर्थं मीनाक्षी सुंदर स्वामिनः प्रीत्यर्थं आदिवेल्ली पूजां च करिष्ये ऊञ्जल् सेवा पूजां च करिष्ये आदौ निर्विघ्न प्रदाप्यर्थं श्री महागणाधिपति पूजां च करिष्ये तदङ्ग कलशाराधनं करिष्ये कलसङ्गन्ध पुष्पाक्षतान् निक्षिप्य हस्तेनाच्छाद्य कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः मूले तत्र शिव ब्रह्मा मध्ये मातृगणास्मृताः कुक्षे तु सागरः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदे यजुर्वेदस्सामवेदोऽथर्वणः अङ्गैः दैता सर्वे कलशां समाश्रिताः आकलशे एष धावति श्येनो ब्रह्मविगाहते अभिद्रोणाकनिक्रतु इमं मे गङ्गे यमुने सरस्वति सुतद्रस्तामुखं असिक्नयामरद्वदं विदस्य याज्ये गेये शृणोश्चाशुषोमया गङ्गे जमुने चैव गोदावरी सरस्वति नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी प्रतिख्याता पञ्चगङ्गा प्रकीर्तिताः आयान्तु श्रीमहागणाधिपति पूजार्थं कारकाः कलशोदकेन देवम् आत्मानं पूजाद्रव्याणि च सम्प्रोक्ष्य तदङ्गध्यानं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजानन पद्माख्यं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे स्वामिन् जगन्नाथ यावत् पूजावसानकं तावत् तं प्रीतभावेन बिम्बेऽस्मन् सन्निधिं कुरु गणपतिं शान्तं सायुधं तमाहं शक्तिपत्नी पुत्रराजमतम् अस्मिन् हरिद्रिम्बे गणपतिमावाहयामि स्थापयामि पूजयामि असुनेतो पुनरस्माच्चक्षपण प्राणमेहनोर्भे भोगं ज्योत्पश्येम सूर्यमुच्चरन् दमनदेमृयान् स्वस्ति अमृतं वै प्राणा अमृतमाप प्राणानैव धास्थानं वैदे श्रीमहागणाधिपतये नमो नमः। प्राण प्रतिष्ठापन मुहूर्त शुभ मुहूर्तस्तु। स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव अवकुण्ठितो भव प्रसीद प्रसीद स्थिरासनं कुरु। गं गणपतये नमः ध्यायामि। गं गणपतये नमः। आवाहयामि। गं गणपतये नमः। नवरत्नगदेह सिंहासनं समर्पयामि। गं गणपतये नमः। पादयोः पाद्यं समर्पयामि। गं गणपतये नमः। हस्तयोः अर्घ्यं समर्पयामि। गं गणपतये नमः। मुखे आचमनं समर्पयामि। गं गणपतये नमः। शिरसि स्नानं समर्पयामि। स्नानान्तरं शुद्ध आचमनं समर्पयामि। अभिवस्त्रासवसनान्यशाभिधेनो सदघाः पूजमानः अभियन्त्रावर्तमेन हिरण्याभ्यस्वान्नधनो देवतमा। गं गणपतये नमः। वस्त्रयज्ञं समर्पयामि। यज्ञोपेतं परं पवित्रं प्रजापतेर्थाजं प्रस्ताहादो आयुष्यमग्रं शुभ्रं यज्ञोपेतं बलमस्तेजः। गं गणपतये नमः। यज्ञोपेदार्थं पुष्पाक्षतान् समर्पयामि। गन्धद्वारान्तराधर्षाणत्यपुष्टाङ्गरेषिणीम् ईश्वरेकं सर्वभूतानां तामेह पयश्रीं। गं गणपतये नमः। दिव्यश्री परिमళचन्दनार्थं पुष्पाक्षतान् समर्पयामि। आयनेत प्रायणे दुर्वारोहन्त पुष्पणैः हरदास्य पुण्डरे गन्धस्य गृहाय मे अलङ्करणार्थम् आभरणार्थं पुष्पैः अक्षतैः पूजयामि। ॐ गं सुमुखाय नमः। ॐ गं एकदन्ताय नमः। ॐ गं कपिलाय नमः। ॐ गं गजकर्णिकाय नमः। ॐ गं लम्बोदराय नमः। ॐ गं विकटाय नमः। ॐ गं विघ्नराजाय नमः। ॐ गं गणाधिपाय नमः। ॐ गं धूमकेतवे नमः। ॐ गं गजाननाय नमः। ॐ गं बालचन्द्राय नमः। ॐ गं गजाननाय नमः। ॐ गं वक्रतुण्डाय नमः। ॐ गं शूर्पकर्णाय नमः। ॐ गं हेरम्बाय नमः। ॐ गं स्कन्दपूर्वजाय नमः। ॐ गं सर्वसिद्धिप्रदायकाय नमः। कुमारगुरवे नमः। बालगणपतये नमः। तरुणगणपतये नमः। पिङ्गळगणपतये नमः। उच्छिष्टगणपतये नमः। अर्कगणपतये नमः। नृत्यगणपतये नमः। दुण्डगणपतये नमः। विद्यागणपतये नमः। विजयगणपतये नमः। लक्ष्मीगणपतये नमः। श्रीमहागणाधिपतये नमो नमः। नानाविधपरिमళपत्रपुष्प षोडशनामभि पूजान् समर्पयामि। वनस्पतिर्भवेद्व्ये नानागन्धे सन्तः आघ्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। श्रीमहागणाधिपतये नमो नमः। सुगन्धपरं धूपमाग्रापयामि। धूपदीपानन्तरं शुद्धाः समर्पयामि। नैवेद्यम् ॐ भूर्भुवस्सवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। हर्तं त्वा सत्येन परिषिञ्चामि। अमृतमस्तु अमृतावसरमसि। श्रीमहागणाधिपतये नमो नमः। अवसरार्थं नारिकेलशैलघटले पायसान् निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे स्वाहा। मध्ये मध्ये अमृतपानीं समर्पयामि। अमृताभिधानमसि उत्तराभूषणं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। पुनः शुद्धात् समर्पयामि। ताम्बूलं भोगे बले सगत्वरेणागवल्यदलेरितं मुक्ताचूर्णे संयुक्तं ताम्बूलं प्रतिगृह्यतां। ताम्बूलं समर्पयामि। नीराजनं वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि धीरः मामानुकृत्वाभिवदं यदास्ते सन्ततश्रीरस्तु समस्वभदं मङ्गलानि भवन्तु। नित्यतश्रीरस्तु नित्यतभदं मङ्गलानि भवन्तु। श्रीमहागणाधिपतये नमो नमः। नीराजनं दर्शयामि। हर नमः पार्वतीपुत्राय नमः। बोलो गणेश महाराज की जय। सुमुखस्यैकदन्तस्य कपिलो गजकर्णिकः लम्बोदरस्य विकटाघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः बालचन्द्रो गजाननः वक्रतुण्डशोत्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतान् यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्य न जायते। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तः प्रचोदयात्। आखुध्वजाय विद्महे शक्तिहस्ताय धीमहि तन्नो विघ्नः प्रचोदयात्। श्रीमहागणाधिपतये नमो नमः। पादारविन्दयोः वेदोक्तदिव्यसुवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि। भावनया आत्मप्रदक्षिणया सर्वोपचारपूजान् समर्पयामि। यस्य स्मृत्या च नामोक्ततः पूजा क्रियादिषु न्यूनं सम्पूर्णाञ्जासद्यो मन्त्रतमुच्युतं मन्त्रहेण क्रियाहेण भक्तिहेण गणाधिप यत्पूजितं मया देवा परिपूर्णतस्मै। अनया ध्यानावाहनादि षोडशोपचारपूजनेन भगवान् सर्वात्मकः सर्वं क्रियतद्फलं महागणाधिपति सुप्रसन्न वरदो भूत्वा उत्तरे शुभकर्मण्यविघ्नमस्तु भवन्तो कुर्वन्तु उत्तरे शुभकर्मण्यविघ्नमस्तु। श्रीमहागणाधिपति प्रसादो शिरसा गृह्णामि। सहस्रपरमादेवी शतमूलाशताङ्कुरा सर्वगोहर्तमे पापं दौर्वादस्वप्रणाशिनि। गणपति प्रसाद सिद्धिरस्तु। यज्ञेन यज्ञमयन्त देवाः तानि धर्मान् ब्रह्मान्यासन् तेहनागं महिमान् सदन्ते तत्र पूर्वे साध्यासन्ति देवाः। गणपतिं यथास्थानं उद्वासयामि। शोभनार्थे क्षेमाय पुनरा गमनाय च पुनः सन्दर्शनाय च पुनः प्राणानागम्य पूर्वसङ्कल्पप्रकारेण श्रीनागसाई सर्वेषां यजमानानां सङ्घे स्थितानां सह भक्तजनानां क्षेमस्थैर्यधैर्यविजयाभयायुरारोग्य ऐश्वर्याभिवृद्धिदं धर्मार्थकाम्यमोक्षचतुर्विधफलपुरुषार्थयुक्त्यधं मङ्गलगौरी बालङ्गेश्वरस्वरूपस्य श्री मीनाक्षी सुन्दरेश्वरस्वामिनः प्रीत्यर्थं। आडि वेल्लि पूजां च करिष्ये। सायङ्काल समये ऊञ्जल पूजां च करिष्ये। तदङ्ग ध्यानम्। ॐ वन्दे शम्भोमापदं सुरकरं वन्दे जगत्कारणं वन्दे वन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्ननयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। आपातालनभस्थलान्तभवन ब्रह्माण्डमाविस्फुरतु ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोगाप्रदलोकमेश मनुषं रुद्रानुवागान्धवं ध्यायेदीप्सितदद्धये ध्रुवपदं विप्रोपसञ्चेच्छवं मातर्मे मधुकैटभग्नमहिष प्राणापहारोद्यमे हेला निर्मितधूम्रलोचनवदे हे चण्डमुण्डाग्नि निःशेषीकृतरक्तबीजदनुजेन नित्येन शम्भावहे शुम्भध्वं च निशुम्भरास दुरितं दुर्गे नमस्तेऽम्बिके। श्रीमङ्गलगौरिवाङ्गेश्वरस्वामिनः श्रीमीनाक्षी सुन्दरेश्वरस्वामिनः ध्यायामि, सद्योजातं प्रपद्यामि, आवाहयामि। सद्योजाताय वै नमो नमः। आसनं समर्पयामि। भवे भवेन पादयोः पाद्यं समर्पयामि। अतिभवे भवस्तमां हस्तयोः अर्घ्यं समर्पयामि। भवोद्भवाय नमः। मुखे आचमनं समर्पयामि। वामदेवाय नमः। शिरसस्नानं समर्पयामि। आपोष्टामयो भवस्थान ऊर्जे तथातना महेरणाय चक्षते यावश्यवतमोरसस्तस्य भाजते हनः उषधेरिव मातरः तस्मारङ्गमामो यस्य क्षयाय जन्मथा आपो जनैधा जनः। शुद्धोदकस्नानं समर्पयामि। स्नानान्तरं शुद्धात् समर्पयामि। ज्येष्ठाय नमः। वस्त्रधारणं समर्पयामि। श्रेष्ठाय नमः। उपवेदार्थं पुष्पं समर्पयामि। रुद्राय नमः। आभरणार्थं पुष्पं समर्पयामि। कालाय नमः। गन्धान् धारयामि। गन्धद्वारान्तराधरशान्तिपुष्टाङ्गरेषिणीम् ईश्वरें सर्वभूतानां तामेव श्रियं। कालाय नमः। गन्धान् धारयामि। कलविकरणाय नमः। पुष्पं समर्पयामि। बलविकरणाय नमः। पत्रैः पूजयामि, पुष्पैः पूजयामि, कुङ्कुमैः पूजयामि। ॐ भवाय देवाय नमः। ॐ सर्वाय देवाय नमः। ॐ ईशानाय देवाय नमः। ॐ पशुपतये देवाय नमः। ॐ रुद्राय देवाय नमः। ॐ उग्राय देवाय नमः। ॐ भीमाय देवाय नमः। ॐ महते देवाय नमः। ॐ भवस्य देवस्य पत्ने नमः। ॐ सर्वस्य देवस्य पत्ने नमः। ॐ ईशानस्य देवस्य पत्ने नमः। ॐ पशुपतये देवस्य पत्ने नमः। रुद्रस्य देवस्य पत्ने नमः। उग्रस्य देवस्य पत्ने नमः। भीमस्य देवस्य पत्ने नमः। महदो देवस्य पत्ने नमः। ॐ शिवाय नमः। ॐ महेश्वराय नमः। शम्भवे नमः। पिनाकिने नमः। शशिशेखराय नमः। वामदेवाय नमः। विरूपाक्षाय नमः। कपर्दिने नमः। नीललोहिताय नमः। शङ्कराय नमः। शूलपाणवे नमः। खट्वाङ्गिने नमः। विष्णुवल्लभाय नमः। शिपिविष्टाय नमः। अम्बिकानाथाय नमः। श्रीकण्ठाय नमः। भक्तवत्सलाय नमः। भवाय नमः। सर्वाय नमः। त्रिलोकेशाय नमः। श्रुतिकण्ठाय नमः। शिवाप्रियाय नमः। उग्राय नमः। कपालिने नमः। कामारये नमः। अन्धकासुरसूदनाय नमः। गङ्गाधराय नमः। ललाटाक्षाय नमः। कालकालाय नमः। कृपानिधये नमः। भीमाय नमः। परुषहस्ताय नमः। मृगपाणवे नमः। जटाधराय नमः। कैलासवासिने नमः। कवचने नमः। कठोराय नमः। त्रिपुरान्तकाय नमः। वृषाङ्गाय नमः। वृषभारूढाय नमः। भस्मोद्धूलितविग्रहाय नमः। सामप्रियाय नमः। सर्वमयाय नमः। त्रयीमूर्तये नमः। अनीश्वराय नमः। सर्वज्ञाय नमः। परमात्मने नमः। सोमसूर्याग्निलोचनाय नमः। हविषे नमः। यज्ञमयाय नमः। पञ्चरत्नाय नमः। सदाशिवाय नमः। विश्वेश्वराय नमः। वीरभद्राय नमः। गणनाथाय नमः। प्रजापतये नमः। हिरण्यरेतसे नमः। दुर्धर्षाय नमः। गिरीशाय नमः। गिरीशाय नमः। भर्गाय नमः। गिरिधन्वने नमः। गिरिप्रियाय नमः। गुरुनिवाससे नमः। पुराराधये नमः। भगवते नमः। प्रमदाधिपाय नमः। मृत्युञ्जयाय नमः। सूक्ष्मतनवे नमः। जगद्व्यापिने नमः। जगद्गुरवे नमः। व्योमकेशाय नमः। महासेन जनकाय नमः। चारुविक्रमाय नमः। रुद्राय नमः। भूतपतये नमः। स्थानवे नमः। अहिर्पत्न्याय नमः। अष्टमूर्तये नमः। दिगंबराय नमः। शाश्वताय नमः। खण्डपरशवे नमः। पाशविमोचकाय नमः। मृडाय नमः। पशुपतये नमः। देवाय नमः। महादेवाय नमः। अव्ययाय नमः। पूषदन्तविदे नमः। दक्षात्वरहराय नमः। भगनेत्रविदे नमः। सहस्राक्षाय नमः। सहस्रपदे नमः। अपवर्गप्रदाय नमः। अनन्ताय नमः। तारकाय नमः। परमेश्वराय नमः। ఓం ఐం హ్రీం శ్రీం ఓం ఐం హ్రీం శ్రీం ఐం క్లీం సౌః సౌః క్లీం ఐం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. శ్రీమాతా శ్రీమహారాజ్ఞే శ్రీమత్సింహాసనేశ్వరి చిదగ్నిగుండసంభూత దేవకార్యసముద్యత ఉద్యద్భానుదహస్రాభా చతుర్బాహసమన్విత రాగస్వరూపపాశాఢ్యా క్రోధాంగారాంకుశోజ్వల మనోరూపేక్షగోదండా పంచతన్మాత్రదాయక నిజారుణ ప్రభాపూరమద్యుత్కామేశ మానస అనాకల చాదృశ్యా జపక శ్రీ విరాజిత కామేశబద్ధమాంగళ్య సూత్ర శోభిత గంధర కనకాంగితేయూర గమనీయ భుజాన్విత రత్నగ్రేవే చింతాకలోల ముక్త ఫలాన్విత ఓం ద్రీం మాతంగే నమః. ఓం విజయాయ నమః. ఓం శిశువేశ్యే నమః. ఓం శ్యామాయ నమః. ఓం సుఖప్రియాయ నమః. ఓం నిపప్రియాయ నమః. ఓం కదంబన్యే నమః. ఓం మదాఘార్యలోచనాయ నమః. ఓం భక్తానురక్తాయ నమః. ఓం మంత్రేశ్యే నమః. ఓం పుష్పిణ్యే నమః. ఓం మంత్రిణ్యే నమః. ఓం శివాయ నమః. ఓం కళావత్యే నమః. ఓం రక్తవస్త్రాయ నమః. ఓం అభిరామాయ నమః. ఓం సమధ్యమయాయ నమః. ఓం త్రికోణమధ్యనిలయాయ నమః. ఓం చారుచంద్రవదన్యే నమః. ఓం రహస్పూజ్యాయ నమః. ఓం రహకేల్యే నమః. ఓం యోనిరూపాయ నమః. ఓం మహేశ్వర్యే నమః. ఓం భగప్రియాయ నమః. ఓం భగారాధ్యాయ నమః. ఓం సుభగాయ నమః. ఓం భగమాలిన్యే నమః. ఓం రతిప్రియాయ నమః. ఓం చతుర్బాహవే నమః. ఓం సువేణ్యే నమః. ఓం చారహారణ్యే నమః. ఓం చారిహాసిన్యే నమః. ఓం మధుప్రియాయ నమః. ఓం శ్రీజనన్యే నమః. ఓం సర్వాణ్యే నమః. ఓం శివాత్మికాయ నమః. ఓం రాజ్యలక్ష్మీప్రదాయ నమః. ఓం నిత్యాయ నమః. ఓం నిబోధ్యవాసిన్యే నమః. ఓం వీణాపత్యే నమః. ఓం కంపుహండ్యే నమః. ఓం కామేశ్యే నమః. ఓం యజ్ఞరూపిణ్యే నమః. ఓం సంగీతరసికాయ నమః. ఓం నాదప్రియాయ నమః. ఓం నీలోత్పలాయ నమః. ఓం నిత్యులోత్పలాయ నమః. ఓం మదంగతనయాయ నమః. ఓం సర్వజన్యేన్యే నమః. ఓం దివ్య చందన దివ్యాంగే నమః. ఓం కస్తూరితిలకాంజితాయ నమః. ఓం సుభ్రవే నమః. ఓం బింబోష్ట్యే నమః. ఓం మదాలసాయ నమః. ఓం శ్రీ విద్యరాజ్ఞే నమః. ఓం భగవత్యే నమః. ఓం సుధాపాన సుమోదిన్యే నమః. ఓం సంఘాతటంకిన్యే నమః. ఓం గుహ్యాయ నమః. ఓం యోషిత్భూషమూషణ్యే నమః. ఓం కింగరే భూతగిరిబాన్యే నమః. ఓం కౌలిన్యే నమః. ఓం అక్షరరూపిణ్యే నమః. ఓం విద్యుత్ కపోల ఫలకాయ నమః. ఓం ముక్తారత్న విభూషితాయ నమః. ఓం సునాసాధాయ నమః. ఓం తనోమధ్యాయ నమః. ఓం విద్యాయ నమః. ఓం భువనేశ్వర్యే నమః. ఓం భృతుస్తన్యే నమః. ఓం బ్రహ్మ విద్యాయ నమః. ఓం సుధాసాగరవాసిన్యే నమః. ఓం గుహ్య విద్యాయ నమః. ఓం శ్రీ అనవంద్యవంగిన్యే నమః. ఓం యోగ్యంత్రిణ్యే నమః. ఓం రతిలోలభాయ నమః. ఓం త్రైలోక్యే సుందర్యే నమః. ఓం రమ్యే నమః. ఓం సర్వాంగ్యే నమః. ఓం గర్వాణ్యే నమః. ఓం అత్రైక సుమన్యాయ నమః. ఓం జగదాహ్లాదకారిణ్యే నమః. ఓం కల్పాతీతాయ నమః. ఓం కుండలిన్యే నమః. ఓం కళాధరాయ నమః. ఓం మనస్విన్యే నమః. ఓం అచింత్యానాది విభవాయ నమః. ఓం రత్నాసింహనేశ్వరే నమః. ఓం పద్మహస్తాయ నమః. ఓం కమలాయ నమః. ఓం స్వయంభూరూప్రాయ నమః. ఓం కళ్యాణ్యే నమః. ఓం నిత్యపుష్టాయ నమః. ఓం శాంభవ్యే నమః. ఓం వరదాయన్యే నమః. ఓం సర్వవిద్యా ప్రవాజన్యే నమః. ఓం గుహ్యోపవిద్యుద్యమాయ నమః. ఓం నృపవేష్మగదానందాయ నమః. ఓం భక్తే నమః. ఓం జగత్ప్రత్యక్షదాక్షిణ్యే నమః. ఓం బ్రహ్మ విష్ణవ జనన్యే నమః. ఓం సర్వసౌభాగ్యదాయిన్యే నమః. గుహ్యాది గుహ్యగోప్త్రే నమః. ఓం నిత్యక్లిన్యాయ నమః. ఓం అమృతోద్భవాయ నమః. ఓం కైవల్యదాత్రే నమః. ఓం వశన్యే నమః. ఓం సర్వసంపత్ప్రదాన్యే నమః. ఓం త్రేమీనాక్షీతమేధ సుందరేశ్వర స్వామినే నమో నమః. నానావిధ పరిమళపత్ర పుష్ప కుంకుమార్చనం సమర్పయామి. ధూపమాఘ్రాపయామి. ధోరస ధోర్వధోర్వందం ధోర్వదంజోస్మాన్ ధోర్వతి తంధోర్మయం వయం ధోర్వామస్తం దేవానామతి వనస్పత్యర్థవేద్యే నానాగంధే స్వః ఆంధ్రే సర్వదేవానాం ధూపోజం ప్రతిగృహ్యతాం. శ్రీ మంగళగౌర్వాంగేశ్వర స్వామి నమో నమః. మీనాక్షి సుందరేశ్వర స్వామి నమో నమః. సుగంధకరం ధూపమాఘ్రాపయామి. సాక్షాత్ దీపం దర్శయామి. ధూపదీపాంతరం శుద్ధాజం సమర్పయామి. నైవేద్యం మొత్తం మూడు పెట్టేద్దాం. ఓం ప్రోక్ష. पुण्डरीकाक्षाय नमः। अर्धं त्वा सत्येन परिसञ्चामि अमृतमस्तु अमृतावसरमधुसर्वभूतमनाय नमः। ॐ श्री मीनाक्षी सुन्दरेश्वर स्वामिने नमो नमः। अवसरार्थो छनक सहित पायसान् निवेदयामि, अमृतापाहारान् निवेदयामि, अमृतोपाहारान् निवेदयामि, यथा भागान् निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे स्वाहा। मध्ये मध्ये अमृतपाणिं समर्पयामि, अमृताभिधानमसि उत्तरापोषणं समर्पयामि, हस्तो प्रक्षालयामि, पादौ प्रक्षालयामि, पुनः शुद्धात् समर्पयामि। मनान्मनाय नमः। भोगे बलस्य कर्पूरे नागवल्लिदलैरितं मुक्ताचूर्णे संयुक्तं ताम्बूलं प्रतिगृह्यतां। श्री मीनाक्षी सुन्दरेश्वर स्वामिने नमो नमः। मुखशुद्ध्यर्थं ताम्बूलं समर्पयामि, ताम्बूल सर्वणानन्तरं शुद्धाजन्म समर्पयामि, నీరాజనం। ఏం తీసుకున్నా? అది గాలి। అక్కడ కూర ఎప్పుడో పెట్టి నానబెట్టింది। ఇదమాగాం విచక్షణం అవిరాజన్యుహోదన యస్య భాంతరత్మయో యస్య కేతవः యస్యేమా విశ్వా భువనాని సర్వాः సకృత్తిగాధరపదం అగ్నిన్నో దేవస్య భృతే దదాతు। సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి తన్నశ్చక్ర ప్రచోదయాత్। శ్రీ మీనాక్షి సుందరేశ్వర స్వామినే నమో నమః। చక్రహారతం సమర్పయామి। தென்னாடுடைய சிவனே போற்றி, தென்னாட்டவத்னம் தேவா போற்றி போற்றி। అది ఎక్కువ। ఓం పూర్ణావస్థాదిత పూర్ణ పురస్తాదు తన్మధ్యత పూర్ణమాదిగాయ తస్యాం దేవాదిం వదంతః యత్తమేనాగయహమావయంతాం ఉద్భేదవర్యాయువతిస్సు దోషాः పౌర్ణమాదిరాక్షోపమానాः ఆప్యాయీం దేవిరుతాని విశ్వ పురందః నిజమానాయ యజ్ఞో। శ్రీ మీనాక్షి సుందరేశ్వర స్వామినే నమో నమః। కుంభహారతిం సమర్పయామి। హర నమ పార్వతీపతయే, హర హర మహాదేవా। సద్యోజాతం ప్రపద్యామి సద్యోజాతాయ why నమో నమః। భవే భవే నాథ భవే భవస్తమాం భవోద్భవాయ నమః। వామదేవాయ నమో జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమో రుద్రాయ నమః కాలాయ నమః కల వికరణాయ నమో బల వికరణాయ నమో బలాయ నమో బల ప్రమథనాయ నమః సర్వభూతమనాయ నమో మనోన్మనాయ నమః। అఘోరేభ్యో ఘోరేభ్యో ఘోరఘోరేభ్య సర్వేభ్య నమస్తే రుద్రరూపేభ్య తత్పురుషాత్మహ మహాదేవాయ ధీమహి తన్నోర్ద్ర ప్రచోదయాత్। ఈశాన సర్వవిద్యానామీశ్వర సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మా శివో మే అస్తా శివం। మీనాక్షి సుందరేశ్వర స్వామినే నమో నమః। సత్యోజాతాది పంచహార్తిం సమర్పయామి। మంత్రపుష్పం। जनः यत्यगन्तद्जगत्सर्वं दृश्यते श्रूयते पिब अन्तर्बहिः तत्सर्वं व्याप्य नारायणस्ततः। అనంతమవ్యయం గవిగో సముద్రేందం విశ్వజంభవం పద్మకోశ ప్రదేకాశగో హృదయం జాప్యధోముఖం అతో నిష్టావిదస్యాంతేనాభ్యాం పరితిష్టతి జ్వాలమాలాకులం భాతి విశ్వస్యాయుధనం మహత్ సంతతఘోషలాభస్థలం భక్త్యాఘోష సన్నిధౌ తస్యాంతే సుశరఘోషోక్ష్మం తస్మిన్ సర్వం ప్రతిష్ఠితం తస్య మధ్యే మహానగ్నిర్విశ్వాతిర్విశ్వతోముఖః సోగ్రభవ్యం తిష్టన్నాహారమజరః కవిః వేద పుష్పవాన్ ప్రజావాన్ పుషమాన్ భవతి చంద్రమా వా అపాం పుష్పం పుష్పవాన్ ప్రజావాన్ పుషమాన్ భవతి ఏవం వేద యోపామాయతనం వేద ఆయతనవాన్ భవతి అగ్నిర్వా అపామాయతనో ఆయతనవాన్ భవతి యోగ్నేరాయతనం వేద ఆయతనవాన్ భవతి ఆపో వా అగ్నేరాయతనం ఆయతనవాన్ భవతి ఏవం వేద యోపామాయతనం వేద ఆయతనవాన్ భవతి వాయుర్వా అపామాయతనో ఆయతనవాన్ భవతి యో వాయోరాయతనం వేద ఆయతనవాన్ భవతి ఆపో why వాయోరాయతనం ఆయతనవాన్ భవతి ఏవం వేద యోపామాయతనం వేద ఆయతనవాన్ భవతి అసౌ why తపన్నపామాయతనం ఆయతనవాన్ భవతి యో మశ్యతపద ఆయతనం వేద ఆయతనవాన్ భవతి ఆపో వా అముష్యతపద ఆయతనో ఆయతనవాన్ భవతి ఏవం వేద యోపామాయతనం వేద ఆయతనవాన్ భవతి చంద్రమా వా అపామాయతనో ఆయతనవాన్ భవతి యశ్చంద్రమజ ఆయతనం వేద ఆయతనవాన్ భవతి ఆపో why చంద్రమజ ఆయతనో ఆయతనవాన్ భవతి ఏవం వేద యోపామాయతనం వేద ఆయతనవాన్ భవతి నక్షత్రాణి వా అపామాయతనో ఆయతనవాన్ భవతి యో నక్షత్రాణామాయతనం వేద ఆయతనవాన్ భవతి ఆపో why నక్షత్రాణామాయతనో ఆయతనవాన్ భవతి ఏవం వేద యోపామాయతనం వేద ఆయతనవాన్ భవతి పర్జన్యో వా అపామాయతనో ఆయతనవాన్ భవతి యః పర్జన్యస్యాయతనం వేద ఆయతనవాన్ భవతి ఆపో why పర్జన్యస్యాయతనం ఆయతనవాన్ భవతి ఏవం వేద యోపామాయతనం వేద ఆయతనవాన్ భవతి సంవత్సరో వా అపామాయతనో ఆయతనవాన్ భవతి యः సంవత్సరస్యాయతనం వేద ఆయతనవాన్ భవతి ఆపో why సంవత్సరస్యాయతనో ఆయతనవాన్ భవతి ఏవం వేద యోప్సనావం ప్రతిష్ఠితాం వేద ప్రత్యేవ తిష్టతి కిం తద్విష్ణోర్బలమాహుః కా దీప్తిః కిం ప్రజాయనం ఏకో యద్ధారయద్దేవः రేజతే రోదసి ఉభే వాతాద్విష్ణోర్బలమాహుः అక్షరాత్ దీప్తిరుచ్యతే త్రిపదాత్ ధారయద్దేవः యద్విష్ణోరేకముత్తమం ఆతనుష్వ ప్రతనుష్వ ఉద్ధమాధమదంధమ ఆదిత్యే చంద్రవర్ణానాం గర్భమాధేహి యః పుమానో యతఃసిక్తగో సూర్యగతిం చంద్రమసారసంగృహే వారాదంజనయాగ్రేగ్నిం ఏకో రుద్రౌచ్యతే పురుషస్య విద్మసహస్రాక్షస్య మహాదేవస్య ధీమహి తన్నో రుద్రః ప్రచోదయాత్ జాతవేదవేదనవామసోమరాతి యతో నిదహాతి వేదః సనః పురుషదితి దుర్గాన విశ్వానావేవ సింధం దరిదాద్యగ్నిః తామగ్నివర్ణాంతపథాజ్వలంతేం వైరోచనీం కర్మఫలే సుదుష్టాం దుర్గాం దేవీగం శరణమహం ప్రపద్యే సుదరసే నమః అగ్నేత్తం పారయానవ్యోऽస్మాన్ స్వస్తి భరతి దుర్గాని విశ్వా పూస్య వృద్ధే బహుళానుర్వే భవాతో గాయ తనయాయ సంజోః విశ్వానినో దుర్గः జాతవేదస్సింధన్ననావాదిరిదాదిపరిషి అగ్నేత్రమన్మనసా గృణానోऽస్మాకం బోధ్యవిదాతనూనాం పృతనాజితగోసహమానముగ్రమగ్నిగో వేమ పరమాత్ సధస్థాదు సనః పరుషదితి దుర్గాన్ విశ్వాక్షామర్దేవో అతిదురితాత్యగ్నిః ప్రత్నోషగమేడ్యోద్ధరేషు సనాచ్చుహోత నవ్యస్య దత్సి స్వాంచాగ్నేతనమం ప్రయస్వాస్మభ్యం చ భగమాజస్వ గోభిర్జష్టమైజానిషక్తం తవేంద్ర విష్ణు రణసంచరేమ నాగస్య పృష్ఠమవిదంబదానో వైష్ణవీం లోకయహమాదయంతాం కాత్యాయనాయ విద్మహే కన్యకుమార ధీమహి తన్నో దుర్గః ప్రచోదయాత్ న కర్మణా న ప్రజయా ధనేన త్యాగేనైకే అమృతత్తమానుషుః పరేణ నాగన్నిహితం గుహాయాం విభ్రాజతే తద్యతయో విశంతి వేదాంత విజ్ఞాన సునిశ్చితార్థ సన్యాస యోగాద్యుతే శుద్ధతత్వాః తే బ్రహ్మలోకే పరాంతకాలే పరామృతా పరిముచ్యంతి సర్వే. బహరం విపాపం పరమేశ్వభూతం యత్పుండరేకం పురమధ్య తద్గస్థం తత్రాపి దహ్నం గగనం విశోకస్తస్మిన్ యదంతస్తదుపాసితవ్యం యో వేదాదేశ్వర ప్రోక్తో వేదాంతే చ ప్రతిష్ఠితః తస్య ప్రకృతిలీలస్య యః పరస్య మహేశ్వరః. శ్రీ మంగళగౌరీ స్వామినే నమో నమః. శ్రీ మీనాక్షి సుందర స్వామి నమో నమః. పాదారుందయోః వేదోక్త దివ్య సువర్ణ మంత్రపుష్పాంజనం సమర్పయామి. యాని కాని పాపాన్ జన్మాంతరకృతాని చ తాని తాని ప్రణశ్యంతి ప్రదక్షం పదే పదే. పాపోహం పాపకర్మాహం పాపాత్మా పాపదం భవ త్రాహి మాం కృపయా దేవ శరణాగత వత్సల. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భవేన రక్ష రక్ష మహేశ్వర మహేశ్వరి. ప్రదక్షిణ నమస్కారాన్ని సమర్పయామి. అపరాధ సహస్రాణి క్రియంత్యాహరణ సమయ దాసోహిత మాం మత్వా క్షమాపణ పరమేశ్వర పరమేశ్వరి. అపరాధ నమస్కారాన్ని సమర్పయామి. సోమో వా ఏతస్య రాజ్యమాదత్తే यो రాజా సన్ రాజ్యో వా సోమేనేద్ దేవస్వామేతాని హవైకుంష భవంతి ఏతావంతో why దేవానాగో సవాః త ఏవాస్मै తవాన్ ప్రేచ్ఛन्ति తేన మనుస్వంతే రాజ్యాయ దేవసో రాజా భవతి. ఛత్రవాచ్ఛాదయామి చామరాభ్యాం వీజయామి వాయుర్నక్షత్రమభ్యేతి నిష్ట్యాం తిగ్మశృంగవృషభోరోర్వాణः సమేరన్ భువనామాదర్శ్వ అపద్దేశానుగ్రామరాతేः వాయుం దర్శయామి. ఆత్మన్నాత్మన్నిత్యామంత్రియత దర్పం దర్శయామి. శూలాయుధాయ విద్మహే అంకుశాయుధాయ ధీమహి తన్న శూలః ప్రచోదయాత్. శూలాయుధం సమర్పయామి. ఆఖుధ్వజాయ విద్మహే శక్తిహస్తాయ ధీమహి తన్నో ధ్వజ ప్రచోదయాత్. ధ్వజాయుధం సమర్పయామి. మిత్రరవి సూర్య భాను ఖగభూష హిరణ్యగర్భమరీజ్యాదిత్య పవిత్రార్క భాస్కరేభ్యో నమః. సవితృ సూర్య నారాయణం పరబ్రహ్మణే నమో నమః. సూర్యం దర్శయామి. చంద్రమా మనసో జాతః చక్షో సూర్య అజాయత ముఖాదింద్రస్యాగ్నిశ్చ ప్రాణాద్వాయురజాయత. చంద్రం దర్శయామి. நீயும் ஆடுகவே ஆடுக ஊஞ்சல் ஆடுகவே அன்பே அழகே ஆடுகவே ஆடுக ஊஞ்சல் ஆடுகவே அம்மா நீயும் ஆடுகவே ஆடுக ஊஞ்சல் ஆடுகவே அன்பே அழகே ஆடுகவே ஆ ஆ அகிலம் யாவும் மனமகிழ. कामाय कुर्महे समय कामान् काम कामाय मह्यं कामे श्रवये श्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः। मीनाक्षी सुंदरेश्वर स्वामिने नमो नमः। छत्रजामराज सर्वोपचार पूजां समर्पयामि नमः। सानीति एकधा ब्रह्मणोपहरति एकधैव यजमान आयुस्तेजो ददाति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेश्वराज्यं महाराज्यमाधिपत्यं। मीनाक्षी सुंदरेश्वर स्वामिने नमो नमः। छत्रजामरा सर्वोपचार पूजां समर्पयामि। ஓம் ஸ்ரீ ஜெய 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 சக்தி ஜெய ஜெய ஜெயவென பாடி பணிந்தோம் ஜெயமெங்கும் அமைதியை தா. ஓம் ஸ்ரீ ஜெய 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 சக்தி ஜெய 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 சக்தி. ஓம் ஸ்ரீ ஜெய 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 சக்தி ஜெய ஜெய ஜெயவென பாடி பணிந்தோம் ஜெகமெங்கும் அமைதியை தா. ஓம் ஸ்ரீ ஜெய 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 சக்தி. திருப்தியும் இன்பமும் வாழ்வில் துலங்க தேவையெல்லாம் அடைய அம்மம்மா தேவையெல்லாம் அடைய. பாடி முருகிட பணிவாய் அன்பில் என்னை. ஓம் ஸ்ரீ ஜெய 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 சக்தி. இரண்டுகள் போக மூன்றுகள் கலக்க ஈஸ்வரி வரமருள்வாய் அம்மம்மா ஈஸ்வரி வரமருள்வாய். கரம் குவித்தோம் இனி காலை விடோம் அம்மா கரம் குவித்தோம் இனி காலை விடோம் அம்மா கருணையுடன் அணைப்பாய். ஓம் ஸ்ரீ ஜெய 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 சக்தி கா. अमृतेनावृताम्बरे तस्मै ब्रह्मज ब्रह्माय आर्यस्तेष्टिं प्रजां ददोः। श्री मीनाक्षी सुन्दरेश्वर स्वामिने नमो नमः। श्री मङ्गलगौरिबाङ्गेश्वर स्वामिने नमो नमः। सर्वोपचारार्थे उत्तरनीराजनं दर्शयामि। नीराजनानन्तरं शुद्धाग्निं दर्शयामि। अनेन मया कृतेन सायङ्काल आदिवेल्लिपूजनेन भगवान् परमात्मनः धर्मदेवस्थलं श्री मङ्गलगौरिमाङ्गेश्वर स्वाమి देवता दिव्यशरण पादारविन्दार्पितमस्तु। एतत्फलं परमेश्वरार्पितमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिमनीषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ता सुखिनो भवन्तु। काले वर्षितपर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधराः सधराः सन्तु जीवन्तु शरदां शतम्।